प्रधानमंत्री नरेंद्र मोदी अद्य नवदिल्लीस्थ भारतीय कृषि अनुसंधान संस्थाने द्विदिवसीय प्रधानमंत्री कृषक सम्मान सम्मेलन 2022 उद्घाटनं करिष्यति। एतस्मिन् सम्मेलने विभिन्न संस्थान सम्बद्धाः कोट्यधिक कृषकाः अन्तर्जाल माध्यमेन युज्येरन् इत्यपि आकल्यते। प्रधानमंत्री नरेंद्र मोदी अद्य अंतर्जालीय दृश्य श्रव्य तंत्रेण गुजराते प्रधानमंत्री जन आरोग्य योजनायाः मुख्यमन्त्र्यमृतस्य आयुष्मान पत्रस्य वितरणस्य च प्रारम्भं करिष्यति। एतस्यां योजनायां 50 लक्षाणि आयुष्मान पत्राणि वितरिष्यन्ते। दिल्ली राज्यस्य मदिरा नीतौ भ्रष्टाचारारोप कारणात् केजरीवाल प्रशासनस्य समस्याः संवर्धिताः। प्रकरणस्य केन्द्रीयान्वीक्षण समवायेन चर्चार्थम् उपमुख्यमंत्री मनीष सिसोदिया अद्य आहूतः। कांग्रेस दलस्य अध्यक्षपदाय निर्वाचनार्थम् अद्य मतदानं भविष्यति। सर्वेषां राज्यानां प्रतिनिधयः स्वीय मतदान केन्द्रेषु मतदानार्थं गमिष्यन्ति। ICC 20x20 विश्व चषक स्पर्धायाम् अद्य निर्णयचक्रस्य स्पर्धाद्वयं क्रीडिष्यते। प्रथमा स्पर्धा वेस्ट इंडीज दलस्य स्कॉटलैंड दलेन सह, द्वितीया च जिम्बाब्वे आयरलैंड दलयोर्मध्ये भविष्यति। अभिवादे अहमस्मि तेजप्रकाशः। अत्र भवतां भवतीनां च स्वागतम् एतस्मिन् DD न्यूज़ वार्ता प्रसारणे। अथेदानीं वार्ताः विशदय। प्रधानमंत्री नरेंद्र मोदी अद्य नवदिल्लीस्थ भारतीय कृषि अनुसंधान संस्थाने द्विदिवसीय प्रधानयात्रायां कृषक सम्मान सम्मेलन 2022 उद्घाटनं करिष्यति। समस्तदेशात् प्रायः 13,000 कृषकाः प्रायः 500 कृषि स्टार्टअप इत्यभियाने प्रतिभागं करिष्यन्ति इति। एकमञ्चे सर्वान् आनेतुम् अयं प्रयासः क्रियते। एतस्मिन् सम्मेलने विभिन्न संस्थान सम्बद्धाः कोट्यधिक कृषकाः अन्तर्जाल माध्यमेन युज्येरन् इत्यपि आकल्यते। अत्र हि शोधकर्तारो, नीतिनिर्मातारो, अन्यपक्षधारकाः अपि भविष्यन्ति। प्रधानमंत्री प्रत्यक्ष लाभान्तरण माध्यमेन प्रधानमंत्री कृषक सम्मान निधिमपि समर्पयिष्यति। एतस्यां योजनायां पात्र कृषक परिवाराय प्रतिवर्षं 6,000 रूप्यकात्मक राशिः त्रिवारं प्रदीयते। प्रधानमंत्री कृषक सम्मान निधि माध्यमेन पात्र कृषक परिवारैः 2 लाख कोटि रूप्यकाधिकानि प्राप्तानि। लब्ध सूचनानुसारं प्रधानमंत्री एतस्मिन् अवसरे कृषि स्टार्टअप सम्मेलनस्य प्रदर्शन्याश्च उद्घाटनं कुर्यात्। प्रायः 300 स्टार्टअप कृष्योपरान्तं च मूल्यवर्धित समाधाने अथापि आपूर्ति श्रृंखलायां स्वनवाचारान् प्रदर्शयेत् इत्यपि। सहैवासौ रसायनोर्वक मन्त्रालयान्तर्गतानां 600 प्रधानमंत्री कृषक समृद्धि केन्द्राणामपि उद्घाटनं कुर्यात् इत्यपि आकल्यते। प्रधानमंत्री नरेंद्र मोदी अद्य अंतर्जालीय दृश्य श्रव्य तंत्रेण गुजराते प्रधानमंत्री जन आरोग्य योजनायाः मुख्यमन्त्र्यमृतस्य आयुष्मान पत्रस्य च प्रारम्भं करिष्यति। यस्य पत्रस्य वितरणम् अद्यतः भवेत्। योजनायां समस्त गुजराते समस्त लाभार्थिभ्यस्तदावास एव 50 लक्षाणि आयुष्मान पत्राणि वितरिष्यन्ति। ध्यातव्यमस्ति प्रधानमंत्री मोदी गुजरातस्य तत्कालीन मुख्यमंत्री रूपेण 12 सहस्राब्दे निर्धनान् रोगोपचारे महद्व्ययात् शेषणाय मुख्यमन्त्र्यमृतं योजनां प्रारब्धवान् आसीत्। पश्चात् एतस्यां योजनायाम् अनेके अन्य समूहाः अपि सम्मिलिताः। ततः योजना चेयं मुख्यमंत्री अमृतम वात्सल्य नाम्ना ख्याता। एतस्याः सफलतां वीक्ष्य प्रधानमंत्री आयुष्मान भारत प्रधानमंत्री जन आरोग्य योजनाम् आरब्धवान्। अत्र निर्धनाय चिकित्सायै प्रतिवर्षं 5 लाख रूप्यकाणि साहाय्यत्वेन प्रदीयन्ते। गुजरात प्रशासनेनापि 19-2 मुख्यमंत्री अमृतम वात्सल्यम आयुष्मान भारत प्रधानमंत्री जन आरोग्य योजनया सार्धम् एकीकृतम्। दिल्ली राज्यस्य मदिरा नीतौ भ्रष्टाचारारोप कारणात् केजरीवाल प्रशासनस्य समस्याः वर्धिताः। प्रकरणस्य अन्वीक्षणकर्तृणा केन्द्रीयान्वीक्षण समवायेन चर्चार्थम् उपमुख्यमंत्री मनीष सिसोदिया अद्य आहूतः वर्तते। केजरीवाल प्रशासने दिल्ल्याः नूतन मदिरा नीत्यान्तर्गतं
1,40,000,000 राजस्वहानेः आरोपोऽस्ति। तत्र मनीषः सिसोदिया ट्वीट माध्यमेन सूचितवान् यत् प्रश्नचर्चायां पूर्णसहयोगं करिष्यत्यसौ इति। कांग्रेस दलस्य अध्यक्षपदाय निर्वाचनार्थम् अद्य मतदानं भविष्यति। दलस्य निर्वाचन प्रभारी मधुसूदन मिस्त्री उक्तवान् यत् सर्वेषां राज्यानां प्रतिनिधयः स्वीय मतदान केन्द्रेषु प्रातः 10 वादनात् सायं 4 वादनपर्यन्तं मतदानं गन्तुं शक्नुवन्ति। मंगलवासरे मतदानपेटिकाः दिल्लीं प्राप्स्यन्ति। बुधवासरे च मतगणना भविष्यति। कांग्रेस दलस्य अन्तरिमाध्यक्षा सोनिया गांधी, भूतपूर्व प्रधानमन्त्री मनमोहन सिंहश्च दिल्ल्यां दलमुख्यालये मतदानं करिष्यतः। कांग्रेस नेता मल्लिकार्जुन खड़गे, शशि थरूरश्च इत्यनयोः मध्ये साक्षात् स्पर्धाभावः वर्तते। केन्द्रीयः रक्षामन्त्री राजनाथ सिंहः अद्य प्रभृति गुजरातस्य 4 दिवसीय यात्रायै गमिष्यति। एतस्मिन् अवसरे असौ अद्य गान्धीनगरे राष्ट्रीय रक्षा विश्वविद्यालयस्य दीक्षान्त समारोहं सम्बोधयिष्यति। एतदतिरिच्य रक्षामन्त्री मोदी @20 पुस्तकस्य गुजराती भाषानूदितस्य विमोचन समारोहे भागं ग्रहीष्यति। अथापि सः गुजराते रक्षा प्रदर्शनी 2022 समारोहे अपि भविष्यति। ध्येयमस्ति रक्षानुसन्धान विकास संघटनेन 18तः 12 दिनाङ्कपर्यन्तं गान्धीनगरे प्रदर्शनी कार्यक्रमस्य आयोजनं विधीयते, यत्र रणनीतिक सामरिकास्त्र प्रणालिभिः रक्षोपकरण प्रौद्योगिकीभिः सहितानां 30-40 उत्पादानां विस्तृत श्रृंखला प्रदर्शयिष्यते। एतस्मात् पृथक् रक्षामन्त्री गान्धीनगरे 12 रक्षा प्रदर्शनी काले भारत-आफ्रीका रक्षा वार्तासु आफ्रीका राष्ट्र रक्षामन्त्रिणां प्रामुख्यम् अपि भजिष्यति। प्रधानमन्त्री नरेन्द्र मोदिनः उपक्रमकारणात् संयुक्त राष्ट्रम् आगामि वर्षम् अन्ताराष्ट्रियान्नवर्षत्वेन घोषितः। एतस्मादेव पोषकान्न विषये देशे विदेशे जागरूकतावर्धनेन सार्धम् एषां निर्यातोऽपि संवर्धिष्यति। प्रशासनेन संयुक्त राष्ट्रं पुरतः आगामि वर्षम् अन्ताराष्ट्रियान्नवर्षत्वेन घोषणाय प्रस्तावः दत्तः आसीत्। भारतीय प्रस्तावाय 72 देशैः समर्थनं कृतं। संयुक्त राष्ट्र महासभया च अन्ताराष्ट्रियान्नवर्षत्वेन आगामि वर्षं घोषितम्। देशस्य प्रथितान्ताराष्ट्रियः कृषिवैज्ञानिकः डॉक्टर R.K. पालः उक्तवान् यत् भारतीय प्रशासनं बृहदन्नं वर्धयति। ओपेक प्लस समूहस्य सदस्यदेशैः अस्मिन् मासे तैलापचय निर्णयस्य समर्थने सहमतिः प्रकटिता। अमेरिकानुसारम् अत्र रूसस्य वैदेशिकलाभः भविष्यति। तत्रैव सऊदी अरबेन अमेरिकायाः आरपाणिः तिरस्कृत्वा स्पष्टं कृतं यत् यूक्रेन आक्रमणे मास्को इत्यस्य समर्थनं न करोति। युगाण्डायाम् इबोला रोगप्रकोपकारणात् जनपदयोः द्वयोः 3 सप्ताहात्मकस्य गमागमप्रतिषेधस्य घोषणा सञ्जाता। मुम्बैण्डे तत्समीपवर्ती च कसण्डक इत्यत्र महामद्यालय, रात्रिगेहक, पूजास्थल, मनोरञ्जनस्थलानि निरुच्यन्ते। रोध-प्ररोधादेशः प्रवर्त्यते। एतत् प्रकोपसङ्क्रान्तेषु 58 19 रोगिणः मृताः। संख्या इयं वर्धितुमपि अर्हति। अधिकारिभिरुक्तं यत् प्रकोपः केन्द्रीयजनपदयोः मुम्बैण्डे कसाण्डा इत्यत्र केन्द्रितः वर्तते। राजधानीं कम्पालां न प्राप्तः। एतत् प्रकोपः सितम्बर मासे राजधानी कम्पालातः प्रायः 80 किलोमीटर परिमितं दूरं स्थिते मुम्बैण्डे इत्यत्र आरब्धः आसीत्। स एव इदानीं केन्द्रः सिद्धः वर्तते। यूक्रेनस्य डोनबास क्षेत्रस्य 2 नगरौ निकषा रूसाक्रमणं प्रवर्तते। यूक्रेनस्य राष्ट्रपतिः जेलेन्स्की ह्यः स्वीय दृश्यांकन संबोधने उक्तवान् यत् डोनबासे प्रवर्तिते युद्धे प्रमुखत्वेन सोलेदार बाखमत नगरौ स्तः। अत्र भीषण युद्धः प्रवर्तते। तुर्की रक्षामंत्री हुलुसी अकारः यूक्रेनस्य च मन्त्री अलेक्जेंडर कुब्राकोव इस्तांबुल स्थित संयुक्त समन्वय केन्द्रस्य यात्रां कृतवन्तौ। ताभ्यां रविवासरे कालासागर उपक्रमविषये सूचनां दत्तवन्तौ। सूचना दत्ता JCC इत्यत्र एकस्मिन् संवाददातृ सम्मेलने अकारः उक्तवान् यत् 45 जलयानैः यूक्रेनस्य पत्तने अन्नं प्रापितं। यतोहि जुलाई मासे संयुक्तराष्ट्रस्य भ्रष्टाचारेण एतत् पणं प्रभावी जातमासीत्। यूक्रेनस्य मन्त्री कथितवान् यत् उपक्रमारम्भः प्रवर्तेत एव
यूक्रेनः विश्वे उपक्रमान् मूल्यमध्यस्थं भद्रतया जानाति स्म। इटली देशस्य राजधान्याः रोमवासिभिर्विद्युतवातेन्धनयोर्वर्धितशुल्कविरुद्धं प्रदर्शनं कृतम्। एतेषु प्रदर्शनेषु उपशतजनाः मार्गेषु प्रदर्शनं कृतवन्तः। प्रदर्शनकारिभिरुच्चोर्जायाः मूल्यप्रभावात् अवशेष्टुं देयकपत्रेषु अपचायार्थं वेतनवृद्ध्यर्थं सामाजिकलाभार्थं च याचना विहिता। यूक्रेनदेशे युद्धकारणादूर्जायाः अतिमूल्येन यूरोपे ऊर्जासङ्कटम् उत्पन्नं वर्तते। खेलवार्तासु ICC 20-20 विश्वचषकस्पर्धायामद्य निर्णयचक्रस्य स्पर्धाद्वयं क्रीडिष्यति। प्रथमचक्रस्य ब समूहे वेस्ट इण्डीज़ दलस्य स्कॉटलैंड दलेन सह स्पर्धा भविष्यति। विगत विश्वचषकस्य निर्णयचक्रे शीर्षस्थाने स्कॉटलैंड दलमासीत्, परमिदानीं तेषां प्रदर्शनं सम्यक् न आसीत्। स्कॉटलैंड दलेन विगत 5 स्पर्धासु एकापि स्पर्धा न विजिता। दिवसस्य द्वितीया स्पर्धा जिम्बाब्वे आयरलैंड दलयोः भविष्यति। इयं स्पर्धा होवार्ड स्थले भविष्यति। उभयोर्दलयोरधुना यावत् 20-20 विश्वचषकस्पर्धायाम् इतिहासे तावत् सम्यक् प्रदर्शनं नास्ति। एतद्वार्ता संस्करणमिदानीं सम्पद्यते। अभिनवाभिर्वार्ताभिः सह पुनरुपस्थास्यामः। तावत् मङ्गलं भूयात्।